श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 40 पूतनामोक्षम्। तदनु नन्दममन्दशुभास्पदं नृपपुरीं करदानकृते गतं समवलोक्य जगाद भवत्पिता विदितकंससहायजनोद्यमः। अयि सखे तव बालकजन्म मां सुखयतेऽद्य निजात्मजन्मवत् इति भवत्पितृताम्रजनायके समधिरोऽप्यशंसतमादरात्। इह च सन्ध्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायको भवदपायभिया द्रुतम् आययौ। अवसरे खलु तत्र च काचन प्रजपते मधुराकृतिरङ्गना तरलषट्पदलालितकुन्दला कपटपोतकते निकटं गता। सपदि साहृतबालकचेतना निशिचरान्वयजा किल पूतना व्रजवधूष्विह केयमिति क्षणं विमृशतीषु भवन्तमुपाददे। ललितभावविलासहृतात्मभिः युवतिभिः प्रतिरोद्धुमपारिता स्तनमसौ भवनान्तनिषेदुषी प्रददुषी भवते कपटात्मने। समधिरुह्य तदङ्गम् अशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषिथ दुर्विषदूषितम्। असुभिरेव समं धयति त्वयि स्तनमसौ स्तनितोपमनिस्वना निरपदत् भयदायिनि जम्बपुः प्रतिगता प्रविसार्य भुजावुभौ। भयदघोषणभीषणविग्रह श्रवणदर्शनमोहितवल्लवे व्रजपदे तदुरस्थलखेलनं ननुभवन्तम् अगृह्णत गोपिकाः। भुवनमङ्गलनामभिरेव ते युवतिभिर्बहुधा कृतरक्षणः त्वमयि वातनिकेतननाथ माम् अगदयन् कुरु तावकसेवकम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।